दानक्रियायाम् अन्वय अनापत्य कारकत्व अनापत्तिरिति हेलाराजः तत्र वाक्यपदीय व्याख्याने उक्तम्। उपकार्य उपकारकत्व संबंधः तादर्थ्य चतुर्थ्यर्थः ब्राह्मणाय दधि इत्यादौ ब्राह्मण उपकारकं दधि इति बोधादिति दिक्। एवम् अर्थे उक्ते तादर्थ्य चतुर्थ्याः कः अर्थः, तादर्थ्यम् इत्यस्य कः अर्थः इति संशये तत्र सिद्धान्तः उच्यते उपकार्य उपकारकभाव संबन्धः तादर्थ्य चतुर्थ्यर्थः। उपकार्य उपकारकत्व भाव संबन्धः तादर्थ चतुर्थ्याः अर्थः। उदाहरणम् उच्यते ब्राह्मणाय दधि इति। ब्राह्मणाय दधि, दधि ब्राह्मणाय उपकारकं भवति, ब्राह्मणः उपकार्यश्च भवति। ब्राह्मणः उपकार्यः, दधि उपकारक इति उपकार्य उपकारक भावः तत्र चतुर्थ्यर्थः तादर्थ्यर्थः। तत्र पूर्वोक्तरीत्या स्वर्गप्राप्तिरूपफलादिकं तत्र नास्ति, केवलं उपकार्य उपकारकभाव एव तत्र सम्बन्धः। एवम् उपकार्य उपकारकभावसम्बन्धात् तत्र तादर्थ्यं वर्तते, तादर्थे चतुर्थी च भवति। ब्राह्मणाय दधि इत्यादौ ब्राह्मण उपकारकं दधि इति बोधात्। अन्यथा किञ्चिदप्युक्तं तत्र सिद्धान्तकौमुद्यां तादर्थ्यम् इत्यनेन चतुर्थी तदर्थ अर्थबलिहित सुखरक्षितैः इति सूत्रे तदर्थ शब्देन प्रकृति विकृति भाव एव गृह्यते इत्यपि उक्तं। तदर्थ शब्देन तादर्थेन प्रकृति विकृति भावः एव उच्यते। यूपाय दारु यूपदारु इति तत्र उदाहरणं च उक्तं। दारुण यूपः क्रियते, तथा च यूपस्य दारुणः च प्रकृति। यूपः विकृति, दारुः प्रकृतिः इति तत्र प्रकृतिविकृतिभावः उच्यते। तादृशप्रकृतिविकृतिभाव एव तादर्थे चतुर्थी भवति इत्यपि तत्र उक्तं वर्तते। सर्वदापि ब्राह्मणाय गां ददाति इत्यत्र किं नास्ति, तत्र तादर्थ्य चतुर्थ्यर्थत्वं नास्ति, तस्य कारकविभक्तित्वात् क्रियायाम् अन्वयः आवश्यकः इत्यतः। अथ आपादानत्वम्। तत्तद कर्तृसमवेद तत्तत् क्रियाजन्य प्रकृतधातु अवाच्य विभागाश्रयत्वम् आपादानत्वं। तदेव अवधित्वं। विभागश्च न वास्तव संबंधपूर्वको वास्तव एव, किन्तु बुद्धिपरिकल्पित संबंधपूर्वको बुद्धिपरिकल्पितोऽपि। माथुराः पाडलीपुत्रकेभ्यः आढ्यधराः इत्यादौ बुद्धिपरिकल्पित अपायाश्रयणेनैव भाष्ये पञ्चमी साधनात्। अतएव चैत्राद मैत्रः सुन्दरः इत्यादिः लोके प्रयोगः। अपादानम्। ध्रुवम् अपाये अपादानम् इति सूत्रं वर्तते। ध्रुवम् अपाये अपादानं। तत्र उक्तम् अपायो विश्लेषः, तद् विश्लेषः विभागः। अपायो विश्लेषः विभागः। तस्मिन् साध्ये, तस्मिन् अपाये साध्ये अवधिभूतं कारकम् अपादानसंज्ञं स्यात्। अवधिभूतं कारकम्, अवधिभूतं कारकम् इति ध्रुवशब्दस्य अर्थः। ध्रुवशब्दे श्रुते तु ध्रुस्थैर्ये इति धातुः। ध्रुस्थैर्ये इति धातोः नन्दिग्रहपचादिभ्यो लुणिन्यचः इति सूत्रेण अच् प्रत्यये निष्पन्नं रूपं भवति ध्रुवम् इति। तथा च ध्रुवशब्दश्रवणे अस्माकं बुद्धिः जायते यद् स्थिरं तिष्ठति इति, ध्रुवं भवति इति। किन्तु तस्य ध्रुवम् इत्यस्य स्थिरम् इत्यर्थः नास्ति, स्थिरम् इत्यर्थः नास्ति।
इति अत्र उच्यते। विभागस्य आश्रय एव ध्रुवमित्यनेन उच्यते। अपायः अपायः यस्मात् भवति तादृश अपायस्य आश्रय एव ध्रुवशब्देन उच्यते। तत्तत् कर्तृ समवेद तत्तत्क्रियाजन्य प्रकृतधात्ववाच्य विभागाश्रयत्वम् अपादानत्वम्। तत्तद् कर्तृ समवेदम्, तत्तद् कर्तरि समवाय संबंधेन यद वर्तते तद तत्तत् कर्तृ समवेदम्। क्रिया क्रियावतोः समवायेव संबंधः, क्रिया क्रियावतोः समवायः संबंधः। कर्ता च क्रियावत् क्रियावान् भवति। अत उच्यते तत्तद् कर्तृ समवेद, तत्तद् कर्तरि समवायेन सम्बद्धं तत्तद् क्रियाजन्यं, तत्तद् क्रियाजन्य प्रकृतधात्व अवाच्य, प्रकृतधात्व अवाच्य पूर्वमेव उक्तं। वृक्ष तत्र वृक्षं त्यजति खगः इत्यत्र उक्तम्। अपादानसंज्ञायां कः गृह्यते? प्रकृतधातु अवाच्य विभागः, प्रकृतधातु अवाच्य विभागः अपायः एव गृह्यते इति। तथा च तत्तत्कर्तरि समवायेन सम्बद्धः तत्तद् क्रिया, तत्तद् क्रिया तज्जन्यः, तत्तद् क्रियाजन्यः प्रकृतधातु अवाच्यः, प्रकृतधातुवाच्यो न भवति, प्रकृतवाच्य न भवति यः विभागः तस्य अपादानत्वम्। तत्तत्कर्तृ समवेद तत्तत्क्रियाजन्य प्रकृतधातु अवाच्य विभागाश्रयत्वम् अपादानत्वम् इति। तस्य अयमर्थः तत्तत्कर्तरि समवायेन सम्बद्धं तत्तद् क्रिया तज्जन्यः प्रकृतधातु अवाच्यः प्रकृतधातुवाच्यो न भवति यः विभागः तदा तस्य आश्रयः अपादानः इति। वृक्षात् पर्णं पतति इत्युच्यते। देवदत्तः ग्रामात् आयाति इत्युच्यते। देवदत्तः ग्रामात् आयाति इत्युक्तौ कर्ता देवदत्तः, गमनं क्रिया तत्र समवायसम्बन्धेन वर्तते। तादृश गमनक्रिया जन्यः ग्रामात् विभागः, ग्रामात् आगच्छति इत्युक्तौ ग्रामात् विभागः, गमनक्रियाजन्यः ग्रामात् विभागः। तादृश विभागस्य अवधिः भवति, तादृशविभागस्य अवधिः भवति ग्रामः इति ग्रामस्य अपादानसंज्ञा। एवमेव वृक्षात् पर्णं पतति इत्यादावपि तदेव अवधित्वम्। एदृश अपादानत्वमेव विभागस्य आश्रयं, विभागस्य आश्रय एव अवधिशब्देन उच्यते। विभागश्च न वास्तवसम्बद्धपूर्वको वास्तव एव, किन्तु बुद्धिपरिकल्पित सम्बन्धपूर्वको बुद्धिपरिकल्पितोऽपि। तत्र इदानीम् उक्तं वृक्षात् पर्णं पतति, देवदत्तः ग्रामात् आयाति इत्यादौ वस्तुतः तत्र संयोगः वर्तते, वियोगः वर्तते। अतः वस्तुतः अपादानत्वमपि वर्तते। देवदत्तः ग्रामात् आयाति, तत्र गमनस्य गमनक्रिया देवदत्तेन समवायसम्बन्धेन सम्बद्धः। सः तस्य देवदत्तस्य ग्रामे संयोगः। यदा ग्रामात् आयाति तत्र विभागः, विभागस्य आश्रयः भवति ग्रामः। तस्य अनेन सूत्रेण ध्रुवोपाय अपादानमिति सूत्रेण अपादानसंज्ञा सिद्ध्यति। अपादाने पञ्चमी इति पञ्चमी च सिद्ध्यति। ग्रामादायादि वृक्षात् पतति इत्यादि प्रयोगः।
अपरप्रयोगः अत्र उच्यते। माथुराः पाडलीपुत्रकेभ्यः आढ्यतराः इति। माथुराः मथुरायां वर्तमानाः पुरुषाः पाडलीपुत्रकेभ्यः पाडलीपुत्रे वर्तमान मनुष्यापेक्षया आढ्यतराः इति। तद् कथं? तत्र मथुरायां ये वर्तन्ते पाडलीपुत्रेपि ये वर्तन्ते तेषां मिथः पूर्वं संयोगः नास्ति। संयोग अभावे तत्र वियोगोऽपि न स्यात्, विभागोऽपि न स्यात्। विभागस्य आश्रयत्व अभावात् तत्र अपादानत्वं न स्यात्, पञ्चमी विभक्तिः च न स्यात् इति। माथुराः पाडलीपुत्रकेभ्यः आढ्यतराः इत्युच्यते। तत्र द्विविधाः जनसमूहाः। तत्र माथुरेभ्यः माथुर अपेक्षया आढ्यतरत्वम् इतरेषाम् उच्यते। तत्र वस्तुतः संयोगः नास्ति, संयोगाभावात् विभागोऽपि नास्ति, विभागस्य आश्रयत्वं नास्ति, अपादानत्वं पञ्चमी च न स्यात्। कथं पञ्चमी स्यात् इति चेत् प्रथमं तावत् सामान्येन आढ्यत्वेन रूपेण माथुराणां पाडलीपुत्रकाणां च एकत्वम् उच्यते। सामान्येन आढ्यत्वरूपेण उभयेपि आढ्यः आढ्यत्वरूपेण तत्र सामान्येन माथुराणां पाडलीपुत्रकाणां च एकत्वम् उच्यते। तदनन्तरं तद् कथमुच्यते? अस्मद्बुद्ध्या उच्यते। अस्मद्बुद्धौ माथुराणां पाडलीपुत्रकाणां च सामान्येन आढ्यत्वं वर्तते इति अस्मद्बुद्धौ तद् समूहयोः एकत्वं वर्तते। तदनन्तरं बुद्धौ किमुच्यते? एते आढ्यतराः भवन्ति। माथुरेभ्यः पाडलीपुत्रकाः आढ्यतराः भवति। प्रथमं एक आसीत् आढ्यत्वेन सामान्यरूपेण, इदानीं तु आढ्यतराः इत्युच्यते। ततः तस्मात् विभागः समुदायात् माथुरपाडलीपुत्र इति समुदायात् इदानीं पाडलीपुत्रकाणां विभागः। तत्र पाडलीपुत्रकाणां यः विभागः तस्य आश्रयः भवति माथुराः। अतः तत्र वियोगः वर्तते, विभागः वर्तते, अपादानत्वं पञ्चमी च सिद्ध्यति इति उच्यते। बुद्धिकृतम् अपादानत्वम् इति तत्र भाष्यकारेण उक्तं। बुद्धिकृतम् अपादानत्वं तत्र वस्तुतः अपादानत्वं नास्ति, वस्तुतः विभागः नास्ति, अस्मद्बुद्धिकृतमेव तत्र विभागः, तद्वत् अपादानत्वं च इति। तदेव उच्यते विभागश्च न वास्तवसम्बन्धपूर्वकः। वास्तवसम्बन्धपूर्वक एव भवति इति न। वास्तवसम्बन्धपूर्वोऽपि भवति, वृक्षादवर्णं पतति इत्यादौ। एवञ्च अत्रत्य वाक्ये विभागः न वास्तवसम्बन्धपूर्वकः इत्युक्तौ विभागः वास्तवसम्बन्धपूर्वक एव भवति इति नियमः नास्ति। अपि तु तद्वत् वास्तव एव पूर्वकः, अतः अपादानमपि तत्र वास्तवकः। किन्तु बुद्धिपरिकल्पितसम्बन्धपूर्वकः, बुद्धिपरिकल्पितसम्बन्धपूर्वकः, बुद्ध्या तत्र सम्बन्धः परिकल्पितः। किमुक्तं मया? तत्र माथुराणां पाडलीपुत्रकाणां च सामान्येन आढ्यत्वं वर्तते। तदानीं तत्र बुद्धिपरिकल्पितसम्बन्धः वर्तते। माथुराणां पाडलीपुत्रकाणां च बुद्धिपरिकल्पितः सम्बन्धः वर्तते। तादृशसम्बन्धपूर्वकः विभागः भवति, वियोगः भवति इति। बुद्धिपरिकल्पितसम्बन्धपूर्वको बुद्धिपरिकल्पितोऽपि विभागः इति। विभागश्च इति आरब्धं। तथा च वास्तवसम्बन्धपूर्वको
वास्तवः विभागः एव न गृह्यते इति वास्तवविभाग एव गृह्यते इति नियमः नास्ति। वास्तवसम्बन्धपूर्वकः वास्तवः विभागः एव गृह्यते इति नियमः नास्ति। अपि तु कीदृशोऽपि गृह्यते, किन्तु बुद्धिपरिकल्पितसम्बन्धपूर्वकः बुद्धिपरिकल्पितविभागोऽपि गृह्यते इति। बुद्धिपरिकल्पितसम्बन्धपूर्वकः बुद्धिपरिकल्पितविभागोऽपि गृह्यते। पूर्वं माथुराणां पाटलीपुत्रकाणां च सम्बद्धत्वमुक्त्वा तस्मात् पाटलीपुत्रकाणां विभागः बुद्ध्या उच्यते इति। तत्र उदाहरणम् उक्तमेव, माथुराः पाटलीपुत्रकेभ्यः आढ्यतराः इति। इत्यादौ बुद्धिपरिकल्पित अपायाश्रयणेनैव, अपायः विभागः तस्य आश्रयणेनैव इति भाष्ये पञ्चमे साधनम्। अत एव चैत्राद मैत्रः सुन्दरः इत्यादिः लोके प्रयोगः। तत्रापि सामान्येन सौन्दर्यं गृह्यते, तेन एकत्वं। तदनन्तरमुच्यते चैत्राद मैत्रः सुन्दरतरः इति वक्तव्यं। चैत्राद मैत्रः सुन्दरतरः इति विभागः उच्यते, तेन च अपादानत्वं सिद्ध्यति, पञ्चमी च सिद्ध्यति इति। तत्र ध्रुवशब्दस्य पूर्वोक्तरीत्या अर्थस्य उक्तत्वात् इदं वाक्यवदीयं सङ्गच्छते। अपाये यदुदासीनं चलं वा यदि वा चलं ध्रुवमेव अतदावेशात् तदपादानम् उच्यते इति। अपादाने यद् उदासीनं चलं वा यदि वा अचलं, ध्रुवशब्दस्य अचलम् इत्यर्थः नास्ति, स्थिरम् इत्यर्थः नास्ति इति पूर्वम् उक्तं। तस्य प्रयोजनं वक्तव्यम्। तदर्थम् इदानीम् उच्यते। किं प्रयोजनं? धावतोऽश्वादः पतति इति कौमुद्याम् उदाहरणम् उक्तं। देवदत्तः ग्रामादायादि वृक्षात् पर्णं पतति इत्यादौ वृक्षः ध्रुवः, ग्रामोऽपि ध्रुवः, परन्तु धावतो अश्वात् पतति इत्यत्र तु अश्वः न अचलः भवति, अश्वः चलः भवति। एवं चलनवतः अश्वस्यापि अपादानत्वं सिद्ध्यति। तत्रापि तादृशविषयेपि अपादानत्वसिद्ध्यर्थमेव चलं वा यदि वा अचलम् इत्युक्तम्। अर्थात् ध्रुवशब्दस्य स्थैर्यमित्यर्थः नास्ति इति तत्र उक्तम्। वृक्षं त्यजति खगः तद् पुनरपि उच्यते। वृक्षं त्यजति खगः इत्यादौ अपादानत्ववारणाय प्रकृतधात्व अवाच्येति। अपादानलक्षणे प्रकृतिधात्व अवाच्य इत्युक्तं। प्रकृतधातुवाच्यत्वं मा भूत् इत्युक्तं। तद् किमर्थं? वृक्षं त्यजति खगः इत्यत्र अधिव्याप्तिवारणाय। वृक्षं त्यजति खगः इत्यत्र त्यजति, त्यज् धातुः, प्रकृतधातुः त्यज् धातुः, तस्य अर्थः विभागः। तादृशस्थले अपादानत्वं न भवति। वृक्षात् पर्णं पतति इत्यादौ पद धातुः प्रकृतधातुः, तस्य अर्थः विभागो न भवति, तस्य अथोदेशसंयोग एव भवति। तत्र अपादानत्वं भवति च इति। प्रकृतधातु अवाच्य इति। अथ परस्परस्मात् मेषावपसरतः इत्यत्र अपादानत्वाय तत्तद् कर्तृति। तत्तत्कर्तृसमवेद, तत्तत्कर्तृसमवेदक्रिया इत्युक्तं। तत्र तत्तत्कर्तृसमवेद इत्युक्तस्य किं प्रयोजनम् इति चेत् परस्परस्माद् मेषौ अपसरतः, परस्परस्माद् इति पञ्चमे प्रयोगः। तथा च परस्परस्माद् इत्यस्य अपादानत्वम् आवश्यकम्। तादृश अपादानत्वम् अत्र प्रतिपाद्यते। तत्र अपादानत्वसिद्ध्यर्थं तत्तत्कर्तृ समवेद इत्युक्तं। परस्परस्माद्
मेषौ अपसरतः तत्र मेषद्वयं वर्तते द्वौ मेषौ तत्र वर्तते तयोः सङ्घट्टनं भवति तयोः सङ्घट्टने च प्रथमः मेषः द्वितीयमेषात् अपसरति तदानीं द्वितीयमेषस्य अपादानत्वं प्रथममेषस्य कर्तृत्वं च तदनन्तरं प्रथममेषः द्वितीयमेषात् अपसरति तदानीं तस्य कर्तृत्वं प्रथममेषस्य अपादानत्वं च प्रथम द्वितीय इत्यादि उक्तौ अर्थव्यक्तिः स्याद् वा न वेदि न ज्ञायते तत्र मेषद्वयं वर्तते एकः मेषः अपरस्मात् तयोः सङ्घटनं च वर्तते तत्र एकः मेषः अपरस्मात् मेषात् अपसरति तदा एव मया द्वितीयमेषात् अपसरति इत्युक्तं यथा प्रथमः द्वितीयमेषात् अपसरति तथा द्वितीयस्य अपादानत्वं प्रथमस्य कर्तृत्वं च तद्वत् द्वितीयमेषः यथा प्रथममेषात् अपसरति तथा प्रथममेषस्य अपादानत्वं द्वितीयमेषस्य कर्तृत्वं यः अपसरति तस्य कर्तृत्वं यस्माद् अपसरति तस्य अपादानत्वम् इति विवेकः यस्य अपसरणं भवति यः अपसरति सः कर्ता यस्माद् अपसरति सः अपादानम् इति च एवं परस्परस्माद् इति परस्परस्माद् इति अपादानत्वं द्वितीयः प्रथमात् अपसरति प्रथमः द्वितीयात् अपसरति तदेव परस्परस्माद् इत्यनेन उच्यते तत्र परस्परस्माद् इत्यस्य परस्परस्य अपादानत्वं परस्परस्य अपादानत्वात् परस्परस्माद् इत्यनेन अपादाने पञ्चमी भवति तदर्थं तत्र तत्तद् कर्तृ समवेदक्रिया इत्युक्तं तत्तत् कर्तृ समवेदक्रिया प्रथमः कर्ता तत्समवेदक्रिया द्वितीयः कर्ता तत्समवेदक्रिया इत्यादि तत्तत् कर्तृः समवेदक्रिया क्रियायाः यत्र विभागः भवति तस्य अपादानसंज्ञा एवं च परस्परस्माद् इति अपादाने पञ्चमी सिद्ध्यति इति परस्परस्माद् मेषौ अपसरतः इत्यत्र अपादानत्वाय तत्तत् कर्तृति तत्तद् पशुविशेषनिष्ठ व्यापारजन्य विभागाश्रयत्वात् तत् विभागाश्रयः तत्तद् पशुविशेषः तत्तद् पशुद्वयं वर्तते तत्तद् पशुविशेषः प्रथमः इति उच्यते तत्तद् पशुविशेषनिष्ठ व्यापारः तादृश अपसरणरूपः व्यापारः तादृश व्यापारजन्य विभागस्य आश्रयः तत्तत् पशुविशेषः द्वितीयः पशुविशेषः तथा च तत्तत् पशुविशेषनिष्ठ प्रथमपशुविशेषनिष्ठः यः व्यापारः तज्जन्य विभागः तज्जन्य विभागस्य आश्रयः भवति द्वितीय पशुः द्वितीय पशुनिष्ठः यः व्यापारः तज्जन्य विभागस्य आश्रयः भवति प्रथम पशुः इत्यादि रीत्या द्वयोरपि कर्तृत्वं भवति द्वयोरपि अपादानत्वं च भवति इति द्वयोः कर्तृत्वम् अस्ति द्वयोः अपादानत्वं च वर्तते किञ्च तत्र तत्तत् पशुविशेषनिष्ठ व्यापारजन्य विभागाश्रयः तत्तत् पशुविशेषः किञ्च मेषपदवाच्ययोः पशुविशेषयोः क्रियाश्रयत्व विवक्षा किञ्च मेषपदवाच्ययोः पशुविशेषयोः मेषशब्दस्य अर्थः एव अत्र पशुविशेषः इत्यनेन उच्यते मेषपदवाच्ययोः पशुविशेषयोः क्रियाश्रयत्वविवक्षा वर्तते
क्रियाश्रयत्वविवक्षा वर्तते, अतः तयोः कारकत्वं च वर्तते। क्रियाश्रयत्वविवक्षा परस्परपदवाच्ययोस्तु वाच्ययोः तयोस्तु विभागाश्रयत्व विवक्षा। तदेव पूर्वं मया उक्तम्। अत्र पशुविशेषयोः क्रियाश्रयत्वं व्यापाराश्रयत्वं वर्तते। व्यापाराश्रयस्य विद्यमानत्वात् कर्तृत्वं वर्तते। तत्र च किं च मेषपदवाच्ययोः पशुविशेषयोः क्रियाश्रयत्वात् व्यापाराश्रयत्वात् अपसरणरूप व्यापाराश्रयत्वात् व्यापाराश्रयत्वात् कर्तृत्वं वर्तते। परस्परपदवाच्ययोस्तु परस्परशब्देन अपि तयोः एव वाच्यत्वं, मेषयोरेव वाच्यत्वं, परस्परशब्देन अपि मेषयोरेव वाच्यत्वं। तदापि परस्परपदवाच्ययोस्तु तयोः विभागाश्रयत्व विवक्षयति औपाधिकः तयोः भेदः औपाधिकः इति। द्वयोरपि मेषयोः अपसारणक्रिया वर्तते, तथा च क्रियाश्रयत्वं वर्तते, व्यापाराश्रयत्वं वर्तते इति द्वयोरपि कर्तृत्वं वर्तते। तयोः द्वयोरेव ग्रहणं भवति परस्परशब्देन अपि, द्वयोः मेषयोरेव ग्रहणं भवति परस्परशब्देन अपि, परन्तु परस्परशब्दस्य तत्र न क्रियाश्रयत्वं विवक्षितं, न व्यापाराश्रयत्वं विवक्षितम्, अपि तु तत्र विभागाश्रयत्वं विवक्षितं, न कर्तृत्वं तयोः नास्ति, अपादानत्वमेव। अतः तत्र क्रियाश्रयत्वं न विवक्षितं, क्रियाश्रयत्वं नाम व्यापाराश्रयत्वं न विवक्षितम्, अपि तु विभागाश्रयत्वमेव विवक्षितं। तथा च तत्तद् मेषौ इत्यत्र उक्तः, तत्तद् मेषौ तेन क्रियाश्रयत्वात् कर्तृत्वम् उक्तं। परस्परशब्दस्यापि मेषावेव अर्थः, तथापि परस्परशब्दस्य तु विभागाश्रयत्वात् तत्र अपादानत्वम् इति भेदः तत्र वर्तते इति। किमर्थं भेदविवक्षाभावे को दोषः इति चेत् पूर्वोक्तरीत्या क्रियाश्रयत्वात् व्यापाराश्रयत्वात् मेषयोः कर्तृत्वं स्यात्, अपादान विभागाश्रयत्वात् तयोः मेषयोरेव, परस्परवाच्ययोः तयोः मेषयोरेव विभागाश्रयत्वात् अपादानत्वं च स्यात्। अपादानत्वात् पञ्चमी प्राप्ता, कर्तृत्वात् तृतीया च प्राप्ता, अथवा व्यापाराश्रयत्वात् कर्तृत्वं प्राप्तं, विभागाश्रयत्वात् अपादानत्वं प्राप्तं। तदानीम् अपादानम् उत्तराणि कारकाणि बाधन्ते इति तत्र कर्तृत्वमेव स्यात्, अपादानत्वं न स्यात्। अतः परस्परस्मात् इति वक्तुं न शक्यते इति संशयः। तद्बाधनार्थम् उक्तम् औपाधिको भेदः इति। इदानीम् एकवारमपि वक्ष्यामि। तत्र मेषशब्देन यः उच्यते स एव परस्परशब्देन अपि उच्यते। मेषस्य अपसरणं वर्तते, अपसरणरूपव्यापारस्य आश्रयः भवति मेषः, अतः मेषस्य कर्तृत्वं प्राप्तं। परस्परशब्देन अपि मेष एव उच्यते इत्यतः तत्र अपसरणक्रियायां विभागक्रियायाः आधारः विभागक्रियायाः अवधिः उच्यते इत्यतः तस्य अपादानत्वमपि प्राप्तम्। एवं द्वयोः युगवत् प्राप्तौ
അപാദാനസ്യ കർത്തൃത്വസ്യ ച യുഗപത് പ്രാപ്തൗ അപാദാനം ഉത്തരാണി കാരകാണി ബാധന്തെ ഇത്യുക്തത്വാത് അത്ര കർത്തൃത്വമേവ സ്യാത് അപാദാനത്വം തു ന സ്യാത് ഇതി സംശയഃ. താദൃശ സംശയ പരിഹാരായ താദൃശ പൂർവപക്ഷ പരിഹാരായ ഉച്യത്തെ വിവക്ഷാഭേദാത് അത്ര ഉപാധി രൂപഭേദാത് തത്ര കിം വർത്തതെ മേഷയോः പരസ്പരശബ്ദസ്യ ച ഭേദഃ വർത്തते इति. മേഷശബ്ദസ്യ പരസ്പരശബ്ദസ്യ ച ഔപാധികോ ഭേദഃ इति. ഉപാധിः കേന കൃതഃ इति चेत् ശബ്ദരൂപ ഉപാധിः. ഏകത്ര മേഷഃ ഇത്യുച്യത്തെ അപരത്ര തു പരസ്പര ഇതി ഉച്യത്തെ. തഥാ ച ശബ്ദഃ തത്ര ഉപാധിः ശബ്ദകൃതഃ ഔപാധികः ഭേദः തത്ര വർത്തते. താദൃശ ശബ്ദകൃത ഔപാധിക ഭേദാത് കർത്തൃത്വം അപാദാനത്വം ന ബാധത്തെ. ഭേദഃ വർത്തते. മേഷഃ അന്യഃ പരസ്പരः അന്യः ഇതി ശബ്ദകൃതः ഭേദः വർത്തते. ഏവം ശബ്ദകൃത ഔപാധിക ഭേദാത് കർത്തൃത്വം അപാദാനത്വം ച ന ഏകസ്യൈവ ഇത്യതഃ കർത്തൃത്വം അപാദാനത്വം ന ബാധത്തെ. അപാദാനസംജ്ഞായാം പഞ്ചമി വിഭക്തിഃ സിദ്ധ്യതി ച ഇതി. കിംച മേഷപദവാച്യയോः പശുവിശേഷയോः ക്രിയാശ്രയത്വ വിവക്ഷ പരസ്പരപദവാച്യയോസ്തു തയോः വിഭാഗാശ്രയത്വ വിവക്ഷേതി ഔപാധികः തയോः ഭേദः. തയോः ഇത്യस्य न മേഷയോः ഭേദः अपि तु മേഷശബ്ദस्य പരസ്പരശബ്ദस्य च भेदः इति तयोः भेदः. ശബ്ദസ്വരൂപ ഉപാധികൃത ഭേദോപ്യത്ര ഗൃഹ്യത്തെ. ശബ്ദസ്വരൂപ ഭേദകൃതഃ ശബ്ദസ്വരൂപ ഉപാധികൃതഃ ഭേദോപ്യത്ര ഗൃഹ്യത്തെ ഇതി. യഥാ തത്ര ഉദാഹരണാന്തരം ഉച്യത്തെ ശബ്ദസ്വരൂപകൃതോപി ഇത്യുക്തം തതഃ അർത്ഥകൃതോപി ഇതി വക്തവ്യം. തദേവ ഉച്യത്തെ യഥാ ആത്മാനം ആത്മനാ വേത്തി ഇത്യാദൗ ശരീരാവച്ഛിന്നം കർത്തൃ അന്തഃകരണാവച്ഛിന്നം കരണം നിരവച്ഛിന്നം നിരീഹം കർമ്മ. തത്ര അർത്ഥവിഷയെ ആത്മാനം ആത്മനാ വേത്തി ഇത്യുച്യത്തെ. തത്ര ദ്വൗ ആത്മശബ്ദൗ ആത്മാനം ആത്മനാ വേത്തി. തൃതീയം കസ്യ തത്ര വർത്തते ആത്മാ ഇതി പ്രഥമാന്തം. തഥാ ച ആത്മാ ആത്മനാ ആത്മാനം വേത്തി. ആത്മാ ആത്മനാ ആത്മാനം വേത്തി. പ്രഥമം ആത്മാ ഇതി പ്രഥമാന്തം കർത്ത. ആത്മാനം ഇതി ദ്വിതീയാന്തം കർമ്മ. കഹ കസ്യ കർമ്മത്വം തത്ര ശരീരാവച്ഛിന്നം കർത്തൃ അത്ര ന ഉക്തം. ആത്മാ ഇതി ആത്മാ ഇതി പ്രഥമാന്തഃ ശരീരാവച്ഛിന്നം കർത്തൃ അന്തഃകരണാവച്ഛിന്നം കരണം ആത്മനാ ഇതി അന്തഃകരണാവച്ഛിന്നം കരണം നിരവച്ഛിന്നം നിരീഹം ഈഹാദിരഹിതം ചേഷ്ടാദിരഹിതം സ്പന്ദാദിരഹിതം തത് കർമ്മ. അന്തരാത്മാ കർമ്മ തം ആത്മാനം വേത്തി ഇതി. തഥാ ച ഏക ഏവ ആത്മശബ്ദഃ ഉപാധിഭേദാത് കർത്താ ഭവതി കർമ്മ ഭവതി കരണം ച ഭവതി. തദ്വദത്രാപി പരസ്പര ഇതി മേഷ ഇതി ച ശബ്ദരൂപ ഉപാധിഭേദാത് ശബ്ദരൂപ ഉപാധിഭേദാത് തത്ര തയോः ഭേദः വർത്തते. ഭേദസ്യ വിദ്യമാനത്വാത് കർത്തൃസംജ്ഞയാ അപാദാനസംജ്ഞ ന ബാധ്യത്തെ. കർത്തൃത്വം സിദ്ധ്യതി അപാദാനത്വം ച സിദ്ധ്യതി. അപാദാനത്വാശ്രയേണ പഞ്ചമീ വിഭക്തിഃ ച ഭവതി ഇതി. ഏകസ്യൈവ ശബ്ദഭേദാത് ഭേദഃ ശബ്ദാലിംഗിതസ്യൈവ സർവത്ര ഭാനാത്. ശബ്ദാലിംഗിതസ്യൈവ ശബ്ദരൂപ ഉപാധി സഹിതസ്യൈവ സർവത്ര ഭാനാത്. തദേവ ഉക്തം ഹരിണ.
न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते इति। न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमाद हृदय शब्दानुगमाद हृदय शब्दानुगमाद हृदय शब्दरूप उपाधिरूपं विना सः प्रत्ययः सः बोधः लोके नास्ति। शब्दरूप उपाधिकृतम् एव शब्देन सहितमेव बोधः लोके वर्तते। न सोऽस्ति प्रत्ययः यः शब्दानुगमात् हृदय शब्दज्ञानं विना अर्थज्ञानं नास्ति कोऽपि बोधः न जायते इति। अनुविद्धम् इव अनुविद्धम् इत्यस्य तादात्म्यसम्बन्धः शब्दः अर्थश्च तयोः सम्बन्धः तादात्म्यम् इति उक्तम्। अनुविद्धम् इव ज्ञानं सर्वं शब्देन भासते। अनुविद्धमिव सर्वं ज्ञानं शब्देन भासते। तादात्म्यात् शब्दार्थयोः तादात्म्यात् सर्वं ज्ञानं शब्देन भासते। तत्र इव शब्दस्य किं प्रयोजनम् इति चेत् तादात्म्यसम्बन्धः तादात्म्यम् आरोपितमेव इति बोधयितुम् इव शब्दः प्रयुक्तः। वास्तविकः तत्र तादात्म्यं नास्ति अपि तु आरोपितमेव तादात्म्यम् इति बोधनाय इव शब्दोऽपि प्रयुक्तः। ननु एतद् औपाधिकभेदमादाय एव अत्र अपादानत्वे सिद्धे किं तत्तत्कर्तृ समवेदत्वेन इति चेत् न। पर्वतात् पततो अश्वात् पतति अश्ववाहः इत्यादौ अश्वस्य अपादानत्वाय तत्स्वीकारात्। ननु वृक्षात् पर्णं पतति इत्यादौ तादृशफलाश्रयत्वात् पर्णस्यापि अपादानत्वं विभागस्य दुष्टत्वात् इति चेत् न। परया कर्तृसंज्ञया बाधात्। अत एव अपादानम् उत्तराणि कारकाणि बाधन्ते इति भाष्यं सङ्गच्छते। ननु हि एतद् औपाधिकभेद आदाय एव अत्र अपादानत्वे सिद्धे किं तत्तत्कर्तृसमवेद इत्यनेन इति चेत् न। पूर्वं किम् उक्तं तत्तत्कर्तृसमवेद इत्यस्य किं प्रयोजनम् इत्याकाङ्क्षायाम् उक्तं परस्परस्माद् मेषौ अपसरतः इत्यत्र परस्परस्माद् इत्यत्र अपादानत्वसिद्ध्यर्थं तत्तत्कर्तृसमवेद इत्येतद् इत्युक्तम्। इदानीम् अन्ते तु एवम् आरब्धः। अन्ते तु उक्तं शब्दरूप उपाधिभेदात् परस्परः भिन्नः मेषौ भिन्नः इति इति शब्दरूप उपाधिभेदात् तत्र कर्तृसंज्ञया अपादानसंज्ञायाः बाधः नास्ति अपादानत्वं भवति इति उक्तम्। इदं किमर्थम् इति प्रश्नः। तत्र आरम्भे उक्तं तत्तद् कर्तृ इत्यस्य प्रयोजनं भवति परस्परस्माद् मेषौ अपसरतः इत्यत्र अपादानत्वसिद्धिः इति। अन्ते च उक्तं शब्दरूप उपाधिभेदात् इति। एवं चेत् शब्दरूप उपाधिभेदादेव तत्र परस्परस्माद् इत्यत्र अपादानत्वं सिद्ध्यति। किं तत्तत्कर्तृसमवेदत्वम् इति। तदानीं च किम् आयातं तत्तत्कर्तृसमवेदत्वस्य प्रयोजनान्तरं वक्तव्यं। परस्परस्माद् मेषौ अपसरतः इत्यत्र शब्दरूप उपाधिभेदादेव अपादानत्वं सिद्ध्यति। एवं सिद्ध्यति तर्हि तत्तत्कर्तृसमवेदत्वस्य प्रयोजनान्तरं वक्तव्यं। तद् प्रयोजनान्तरम् उच्यते इत्यर्थः। ननु हि एतद् औपाधिकभेदम् आदाय एव अत्र इत्युक्तौ परस्परस्माद् मेषौ अपसरतः इत्यत्र अपादानत्वे सिद्धे तत्तत्कर्तृकसमवेद इत्यनेन किं प्रयोजनम् इति चेत् पर्वतात् पततो अश्वात् पतति अश्ववाहः इत्यादौ अश्वस्य अपादानत्वाय पर्वतात् अश्वः पतति
अश्वात् अश्ववाहः पतति। तदानीं पर्वतात् अश्वः पतति इत्युक्तौ तत्र पतनक्रिया, तत्तत्क्रिया पतनक्रिया। पतनक्रियायाम् अश्वः कर्ता। तादृश पतनक्रियाजन्य विभागाश्रयत्वं पर्वतस्य वर्तते। ततः पर्वतः अपादानं च भवति। पर्वतः अपादानम्, अश्वः कर्ता च। पुनः अश्वात् अश्ववाहः पतति। अश्वात् अश्ववाहः पतति इत्युक्तौ अश्ववाहः कर्ता, तत्तत् अश्ववाहः कर्ता। अश्ववाहकर्तृक पतनं, पतनमेव तत्र क्रिया। अश्ववाहकर्तृक पतनं प्रति अश्वस्य अपादानत्वं। तत्र अश्वस्य अपादानत्वसिद्ध्यर्थं तत्तत् क्रियते उक्तं। तथा च पर्वतात् अश्वः पतति इत्युक्तौ अश्वस्य कर्तृत्वं, पर्वतस्य अपादानत्वं। अश्वात् अश्ववाहः पतति इत्युक्तौ अश्ववाहस्य कर्तृत्वं, अश्वस्य अपादानत्वं। तादृश अपादानत्वसिद्ध्यर्थम् अत्र तत्तत् कर्तृसमवेत इति। अत्र अपादानत्वं कुतो न सिद्ध्यति इति चेत् तदा अत्र पतनक्रियाद्वयं वर्तते। पतनक्रियाद्वयम् अत्र अश्ववाहस्य पतनं वर्तते, अश्वस्यापि पतनं वर्तते। अतः तत्र द्वयोः कर्तृत्वम् अपादानत्वं च पूर्वोक्तरीत्या अस्ति। एवं कर्तृत्वम् अपादानत्वं च अस्ति इत्युक्तौ अपादानम् उत्तराणि कारकाणि बाधन्ते इत्यनेन तत्र कर्तृत्वमेव स्यात्, अश्वस्य अपादानत्वं न स्यात्। तत्र पर्वतात् पादं प्रति अश्वस्य कर्तृत्वम्, अश्ववाहस्य पतनं प्रति अश्वस्य अपादानत्वम् इत्युक्तम्। एवम् अश्वस्य अपादानत्वं वर्तते, कर्तृत्वं च वर्तते। एवम् अपादानत्वे कर्तृत्वे च प्राप्ते अपादानम् उत्तराणि कारकाणि बाधन्ते इत्युक्तत्वात् अश्वस्य कर्तृत्वमेव स्यात्, अपादानत्वं न स्यात्। तत्र अपादानत्वसिद्ध्यर्थं तत्तद् समवेत इत्युक्तम्। तत्तद् समवेत इत्युक्तौ अश्ववाहस्य पतनं प्रति अश्वस्य अपादानत्वम्, अश्वस्य पतनं प्रति अश्वस्य कर्तृत्वम् इति भेदः वर्तते इति। ननु तत्रापि केवलं शब्दकृत एव भेदः वर्तते इति। तत्र उच्यते पूर्वोक्त उदाहरणवद न भवति इदम् उदाहरणम्। अत्र पतनक्रिया एकैव, पतनक्रिया एकैव। तत्र मेषौ अपसरतः इत्युक्तौ तु शब्दकृताः उपाधिः इत्युक्तं। तत्र मेषौ परस्परश्च एक एव, तथापि शब्दकृतः उपाधिः तत्र वर्तते इत्युक्तम्। अत्रापि शब्दकृतः उपाधिः अस्तु, शब्दकृतः उपाधिभेदात् तत्रापि पर्वतात् अश्वः पतति इति पतति शब्दः, पुनरपि अश्वात् अश्ववाहः पतति इति पतति शब्दः। तत्र अतः पतति शब्दः द्विवारं प्रयुज्यते। तादृश पतति शब्दरूप उपाधिभेदात् अत्रापि अपादानत्वम् अस्तु इति चेत् न भवति। कुतः? यद्यपि पतनक्रिया द्विवारं प्रयुज्यते तथापि क्रिया एकैव इति। पतनक्रिया एकैव। तत्र मेषौ परस्पर इत्यनयोः भेदः वर्तते। अत्र तु क्रिया, तत्र क्रिया नास्ति,
മേഷौ इत्युच्यते परस्परमिति उच्यते नामरूप अत्र तु पतनक्रियैव वर्तते क्रिया तु एक एव इति भाष्यकारेण उक्तं स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रे उक्तं तत्र एकशेषः कुत्र कुत्र एकशेषः भवति इत्यादि जिज्ञासायां तत्र क्रियायाम् एकशेषः भवति इति उक्तं तत्र भाष्यकारेण उक्तं क्रिया एक एव भवति तत्र एकशेषं न प्रयोजयति इत्युक्तं तदा क्रियायाः एकत्वात् यद्यपि पर्वताद् अश्वः पतति अश्वाद् अश्ववाहः पतति इत्यत्र पतति शब्दः द्विवारं प्रयुज्यते तत्रापि एक एव तस्य क्रियात्वात् अतः अत्र कर्तृसंज्ञा अपादानसंज्ञां बाधेत तादृशबाधः मा भूदित्येवमर्थं तत्तत्कर्तृ इत्युक्तं तत्तत्कर्तृ तत्र अश्वकर्तृक पतनं प्रति अश्वः कर्ता अश्ववाहककर्तृक पतनं तत्प्रति अश्ववाहः कर्ता न तु अश्वः कर्ता अतः अश्वस्य किं सिद्ध्यति अपादानत्वं सिद्ध्यति इत्युक्तं न हि तत्र पर्वताद् पततो अश्वात् पतति अश्ववाहः इत्यादौ अश्वस्य अपादानत्वाय तत्स्वीकारात् ननु अपरः विषयः ननु वृक्षात् पर्णं पतति इत्यादौ तादृशफलाश्रयत्वात् पर्णस्यापि अपादानत्वं विभागस्य दुष्टत्वात् इति चेत् न यथा संयोगस्य दुष्टत्वं तद्वत् विभागस्यापि दुष्टत्वं तथा च वृक्षात् पर्णं पतति इत्युक्तौ विभागः वृक्षेऽपि वर्तते पर्णेऽपि वर्तते वृक्षात् पर्णं पतति वृक्षेण संयुक्तः भवति प्रथमं पर्णः तत्र संयोगः उभयत्रापि वर्तते तद्वत् तस्मात् वियोगे वियोगेऽपि विभागोऽपि उभयत्र वर्तते तथा च तत्र वृक्षस्यापि अपादानत्वं स्यात् वृक्षस्यापि अपादानत्वं स्यात् इति ननु वृक्षात् पर्णं पतति इत्य पर्णस्यापि अपादानत्वं स्यादिति अपादानत्वं दुष्टं भवति विभागः दुष्टं भवति उभयत्रापि तिष्ठति वर्णे पर्णेऽपि तिष्ठति वृक्षेऽपि तिष्ठति अस्माभिः इदानीं वृक्षस्यैव अपादानत्वम् उच्यते कुतः पर्णस्य अपादानत्वं न उच्यते इति संशयः परया कर्तृसंज्ञया बाधात् न भवति पर्णः पतति इत्युच्यते तथा च पतनक्रियां प्रति पर्णस्य कर्तृत्वम् अपादानत्वं बाधते इति पूर्वमेव उक्तं बाधात् अत एव अपादानोत्तराणि कारकाणि बाधन्ते इति भाष्योक्तं सङ्गच्छते अत्र कश्चन पूर्वपक्षः उच्यते यत्तु केचित् गत्यनाविष्टत्वे सति तज्जन्य विभागाश्रयत्वम् अपादानत्वम् इति तन्न तत्तद्वाक्ये मेष अश्वयोः अपादानत्व आपत्तेः यत्तु केचित् गत्यनाविष्टत्वे सति गत्याविष्टत्वं नास्ति गत्यावेशत्वं नास्ति गतित्वं नास्ति ध्रुवशब्दस्य स्थैर्य इत्येव अर्थः गतित्वं तत्र नास्ति एवं गत्यनाविष्टत्वे सति तज्जन्य विभागाश्रयत्वम् अपादानत्वं गत्यनाविष्टत्वे सति गत्यभावे सति धौर्ये सति तज्जन्यक्रियायाः विभागक्रियायाः अपादानत्वं भवति इति तन्न तत्तद्वाक्ये मेष अश्वयोः अपादानत्व अनापत्तेः तत्तद्वाक्ये पूर्वोक्तवाक्ये मेषौ परस्परम् अपसरतः इति वाक्ये तद्वत् पर्वतात् पततः अश्वात् पतति अश्ववाहः इति वाक्ये च परस्परस्य अश्वशब्दस्य अपादानत्वं न स्यात् कुतः मेषौ परस्परम् अपसरतः इत्युक्तौ
उभयत्रापि चलनं वर्तते। प्रथमस्य मेषस्यापि चलनं वर्तते, द्वितीयस्य मेषस्यापि चलनं वर्तते। तथा च तत्र किं नास्ति, गत्यनाविष्टत्वं नास्ति। उभयोरपि मेषयोः गत्याविष्टत्वमेव, न तु गत्यनाविष्टत्वं। तद्वत् पर्वतात् पततः अश्वात् पतति, तत्र अश्वस्यापि किं वर्तते, गत्याविष्टत्वमेव वर्तते, न तु गत्यनाविष्टत्वं। यदि अश्वः अत्र तिष्ठति तस्मात् अश्ववाहः पतति, तदानीं किं वक्तुं शक्यते, तत्र गत्यनाविष्टत्वं वक्तुं शक्यते, तत्र गतित्वं नास्ति इति वक्तुं शक्यते। इदानीं तु पर्वतात् अश्वः पतति, तत्र किं वर्तते, गत्याविष्टत्वमेव वर्तते, तस्मात् अश्वात् अश्ववाहः पतति। तथा च अत्र आश्रयस्य अश्वस्य गत्याविष्टत्वमेव, न तु गत्यनाविष्टत्वं। परस्परस्मात् इत्यत्रापि परस्परस्यापि मेषयोः परस्परं तत्र द्वयोरपि गतित्वमेव वर्तते, न तु गत्यनाविष्टत्वम्। अतः तत्र उभयत्रापि अपादानसंज्ञा न स्यात्, अतः इदं लक्षणं न युक्तम् इत्यर्थः। यदपि अपसरद इति सृधातुना गतिद्वयस्यापि उपपादनात् एकनिष्ठां गतिं प्रति इतरस्य अपादानत्वम् अविरुद्धमेव तन्न क्रियायाः एकत्वात्। अतएव न वै तिङन्तानि एकशेषारम्भं प्रयोजयति क्रियायाः एकत्वात् इति भाष्यं सङ्गच्छते। अत्र अयं पूर्वपक्षः। अपसरतः इति अपसरणक्रिया वर्तते, पतति इत्यत्र उक्त इव अत्रापि किं वर्तते, अपसरतः इति अपसरणक्रिया। अपसरतः इति अत्र प्रथम द्विवचनमेव, तथापि तत्र किं वर्तते, अपसरणक्रिया वर्तते इति सृधातुना गतिद्वयस्यापि उपपादनात्, गतिद्वयस्यापि द्वयोः मेषयोः गतिः तत्र वर्तते, द्वयोः गतिः सृधातुना प्रतिपादयते। एवञ्च एकं तत्र एकस्य अपसरणे अपरस्य द्रव्यं वर्तते, तस्य अपसरणे तु इतरस्य द्रव्यं वर्तते। कुत्र एवञ्च कस्य लक्षणस्य युक्तत्वं, गत्यनाविष्टत्वे सति इत्यस्य युक्तत्वबोधनाय पूर्वपक्षः, गत्यनाविष्टत्वे सति यद् उक्तं तस्य साधुत्वबोधनाय अयं पूर्वपक्षः। अपसरतः इत्यत्र सृधातुना गतिः बोधयति। तत्र च एकस्मात् मेषात् अपरः मेषः अपसरति, तदानीं पूर्वस्य मेषस्य गत्यनाविष्टत्वं वर्तते। इतरस्मात् मेषात् तस्य अपसरणे तु द्वितीयस्य गत्यनाविष्टत्वं वर्तते। एवञ्च गत्यनाविष्टत्वरूपम् अपादानत्वं तत्र वर्तते इति तादृशलक्षणस्वीकारे को दोषः, तादृशलक्षणस्वीकारे अत्र अपादानत्वं न सिद्ध्यति इत्युक्तं तन्न समीचीनम् इति चेत् पतति इत्यत्र उक्त इव अत्रापि एकैव क्रिया। यद्यपि एकस्मात् मेषात् अपरः अपसरति, तस्माच्च अपरः अपसरति इत्युच्यते, तथापि तत्र क्रिया एकैव, केवलं शब्दकृत उपाधिरूप एव भेदः। अतः क्रिया एक एव इत्युक्तत्वात् एकस्य अपसरणे इतरस्य द्रव्यं न वर्तते, गत्यनाविष्टत्वं न वर्तते, अतः तादृशलक्षणं न युज्यते इति भावः। क्रियायाः एकत्वादिति भाष्यं सङ्गच्छते। पञ्चम्यर्थो अवधिः, अपादाने पञ्चमी इत्युच्यते। तथा च पञ्चम्यर्थः अवधिः, वृक्षावधिकं पर्णकर्तृकं पतनम् इति बोधः। वृक्षात् पर्णं पतति, वृक्षावधिक पर्णकर्तृक पतनम् इत्यर्थः इति बोधः। पर्वतावधिक
പതനാശ്രയ ഭിന്ന അശ്വാവധിക അശ്വാവാഹകർത്തൃകം പതനം ഇതി ബോധഃ. പർവ്വതാത് പതതോ അശ്വാത് പതതി അശ്വവാഹഃ ഇത്യത്ര പർവ്വത അവധിക പതനം. പർവ്വതാവധിക പതനസ്യ ആശ്രയഃ തത് ആശ്രയ ഭിന്ന അശ്വാവധിക ആശ്രയഃ അശ്വാശ്രയ പതനം. താദൃശ പതനസ്യ കർത്താ ഭവതി കഃ അശ്വവാഹഃ ഇതി. തത്ര പർവ്വതാവധിക പതനം തസ്യ പതനസ്യ ആശ്രയാഭിന്നഃ അശ്വഃ ആശ്രയാഭിന്നഃ അശ്വഃ ആശ്രയാ ഭവതി അശ്വഃ തദവധിക പതനം തദവധിക പതനം പ്രതി ആശ്രയഃ ഭവതി ആശ്രയാഭിന്നം ഭവതി ആശ്രയഃ ഭവതി അശ്വവാഹഃ ഇതി വാക്യാർത്ഥബോധഃ. പരസ്പരമേഷാവധികം ദ്വിത്വാവച്ഛിന്ന മേഷകർത്തൃകം അപസരണം ഇതി ബോധഃ. പരസ്പരമേഷ അവധികം പരസ്പരമേഷ അവധികം ദ്വിത്വാവച്ഛിന്നം മേഷദ്വയം വർത്തതെ. അതഃ ദ്വിത്വാവച്ഛിന്ന മേഷകർത്തൃകം അപസരണം ഇതി ബോധ ഇതി ദിക്ക്.